ओ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्ध य दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचिताय नन्दीश्वरप्रमदनाद महेश्वराय मन्दारमुख्य बहु सुपूजिताय तस्मै मकाराय नमशिवाय शिवाय शिवाय गौरीवदनाब्दबृन्द सूर्याय दक्षद्वरनाशकाय, श्रीनीलकण्ठाय वृषभाजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवाचितशेखराय चन्द्रार्कवैश्वा नरलोचनाय तस्मै वकाराय नमः शिवा यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते शिवेन, शिवेन सहमो Mm.